આજે 11 છે વૈષ્ણવ સંપ્રદાય ભગવાનનો 15મો અધ્યાય ગીતાજીનો પુરુષોત્તમ યોગ ભગવાનને આપણે સંભળાવીએ અને આપણું જીવન ધન્ય બનાવીએ। અથ ગીતાયાં પંચદશોऽધ્યાયઃ પુરુષોત્તમ યોગઃ। શ્રી ભગવાન ઉવાચ ઊર્ધ્વમૂલમધઃશાખમશ્વત્થં પ્રાહુરવ્યયં છંદાંસि યસ્ય પર્ણાनि યસ્तं વેદ સ વેદવિદ્ અધશ્ચોર્ધ્વં પ્રસુતાस्तस्य શાખા ગુણપ્રવૃદ્ધા વિષયપ્રબાલા અધશ્ચ મૂલાન્યનુસંતતાનિ કર્માનુબંધેનિ મનુષ્યલોકે નરોપવશ્ય તથોપલભ્યતે નાન્તો ન ચારુર્ન ચ સંપ્રતિષ્ઠા અશ્વત્થમેनं સુમિરૂઢમૂલ મસંગશસ્ત્રેણ દૃઢેન ચિત્વા તતઃ પદં તત્પરિમાર્ગિતવ્યં યસ્મિन् ગતા ન નિવૃત્તન્તિ ભૂયઃ ત્વમેવ ચાદ્યં પુરુષં પ્રપદ્યે યતઃ પ્રવૃત્तेः પ્રસૂતા પુરાણી નિરમાણમોહાજિતસંગદોષા અધ્યાત્મનિત્યા વિનિવૃત્તકામः દ્વन्द्વૈર્વિमुक्ता सुखदुःखसंज्ञैर्गच्छन्त्यमूઢः पदमं व्ययन्तत् न तदभाश्रयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममेवांसो जीवलोके जीवभूतः सनातनः मनः स्रष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यश्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्तिर्ज्ञानचक्षुषः यतन्तो योगिनश्चैन्यं पश्यन्तात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यगतं तेजो जगद्भाषयतेऽखिलं यश्चन्द्रमसि यश्चाग्नौ तत्तेजो विद्युमामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचामन्नं चतुर्विधं सर्वस्य चाहं हृदसन्निविष्टो मतः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमो पुरुषो लोके क्षर चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्तव्यजैश्वरः यस्माक्षरवतेतोः मक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वद्विज भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद्बुधवावद्दिवंश्च कृतकृत्यश्च भारत। ॐ जय जय तत्सत्। श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगनाम पंचदशोऽध्यायः। श्रीकृष्णार्पणमस्तु। बोलो श्री गोवर्धन नाथ की जय।